वेदैः सर्वाणि कर्मण्या फलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीशा मा भूद्वेदैः निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवत्यर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगस्तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सद्वैकरूपां दृशति हृदि मृदि क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेदैः अपि च विरचितैः शक्तितो भक्तिपूत्यैः नित्यं वद्यां सपत्यां विददयि विभो त्वत्प्रसादं भजेयं श्रीशूद्रास्मत्कथादि श्रवणविरहित आसतान्ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्तशोचाम्यशान्तान् व्यकृत्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृता मां पापोऽयं कृष्णरामेत्यभिलपति निजं गूहितं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्तं बुधांस्ते निन्दत्युच्चैर्हसन्ति त्वयि निहितमतिं तादृशं मा कृता मां श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां शुश्रुवाद्यङ्कितम् अरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैर्विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनादैरिह कलिसमये मानुषा स्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैरखिलधनचिरात् त्वत्प्रसादं भजन्ते जाताश्रेता कृतादावपिः किल कलौ सम्भवं कामयन्ते दैवातस्यैव जातान् विषयविशरसैम्या विभो वञ्चयास्मान् भक्तास्तावत् कलौ श्रुतुमिलभुवि ततो भूरिशस्त्रस्त्रचोच्चैः कावेरीं ताम्रपर्णीमनुकिलकृतमालाञ्च पुण्यां प्रतीचीं हामामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्रसं त्वयाम् आशापाशैर्निबध्या भ्रमयन भगवन् पूरयत्वन्निषेवां दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षेत् परीक्षेत् दन्तुं व्याकृष्टखड्गोऽपि न विनिहितवान् सारवेदी गुणांशात् तस्यैवाद्याशु सिद्धे दशदिहन तथा त्वत्पदे चैषभीरुः यत्तु प्रागेव रोगादिभिः प्रपरहरते तत्र शिक्षयैनं गङ्गा गीता च गायत्रपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नाम वर्णाः एतान्यस्ताप्य यत्तान्यै कलिसमये
त्वत्प्रसाद प्रवृत्त्यां क्षिप्रं मुक्तिप्रदानीत्यभिदधुज क्षिप्रं मुक्तिप्रदानीत्यभिदुः ऋषयस्तेषु मां सज्जयेताः क्षिप्रं मुक्तिप्रदानीत्यभिदधु ऋषयस्तेषु मां सज्जयेताः देवर्षीणां पितॄणामपि च न पुनर्जृणि किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुद सेवचित्तस्थितस्त्वं तन्मे पापोत्ततापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः तन्मे पापोत्ततापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः।